दशकं 64 आलोक्य शैलोधरणाधिरूपं प्रभावमुच्चैस्तव गोपलोकाः विश्वेश्वरं त्वामभिमत्य विश्वे नन्दं भवज्जातकमन्वपृच्छन् गर्गोदितो निर्गदितो निजाय वर्गाय तातेन तव प्रभावः पूर्वादिकस्त्वयि अनुराग येषाम् ऐधिष्ठ तावद् बहुमानभारः ततोऽवमानोदित तत्त्वबोधः सुराधिराजः सह दिव्यगव्या उपेत्य तुष्टावसनष्टगर्वः स्पृष्ट्वा पदाब्जं मणिमौलिना ते स्नेहस्नुतैस्त्वां सुरभिः पयोभिः गोविन्दनामाङ्कितमभ्यषिञ्चते ऐरावतोपाकृतदिव्यगङ्गा पातोभिरिन्द्रोऽपि च जातहर्षः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द जगत्त्रयेशे त्वयि गोकुलेशे तथाभिषिक्ते सति गोपवाटः नाकेऽपि वैकुण्ठपदेऽप्यलभ्यां श्रियं प्रपेदे भवतः प्रभावात् कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तमानेतु मघापुरीं त्वं तां वारुणीं कारणमर्त्यरूपः ससम्भ्रमं तेन जलाधिपेन प्रपूजितस्त्वं प्रतिगृह्यतातम् उपागतस्तक्षणम् आत्मगेहं पिता वदत्तच्चरितं निजेभ्यः हरिं विनिश्चित्य भवन्तमेतान् भवत्पदालोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तद् दुरापम् अन्यैस्त्वमधीदृशस्तान् स्फुरत्परानन्दरसप्रवाहप्रपूर्ण कैवल्यमापयोधो चिरं निमग्ना खलु गोपसङ्घाः त्वयैव भूमन् पुनरुद्धृतास्ते करवदरवदेवं देवकुत्रावतारे परपदमनवाप्यं दर्शितं भक्तिभाजां तदिह पशुपरूपी त्वं हि साक्षात् परात्मा पवनपुरनिवासिन् पाहि मामयेभ्यः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।